कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् क्षुत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमशवृद्धिं च सर्वां निर्णुत मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करेषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवहे श्रियम् मनसः काममाकोतिं वाचा सत्यमधीमहि पशूनां रूपमन्नस्य मयि श्रीश्रेतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपाद्रियन्तु श्रीज्ञाने चिकलीतपदमे गृहे निजदेवी मातरं श्रियं वासय मे कुले आर्द्रां पुत्रणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः मूलाधारस्तोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुः त्वं रुद्रः त्वम् इन्द्रः त्वम् अग्निः त्वं वायुः त्वं सूर्यः त्वं चन्द्रमाः त्वं ब्रह्म भूर्भुवः।